सम्पूर्णलाई नमस्कार, म तारानाथ भण्डारी। श्री चरपट पञ्जरीका स्तोत्रम्। दिनमपि रजनी सायं प्रातः शिशिर वसन्तौ पुनरायातः, कालः क्रीडति गच्छत्ययुस् तदपि नमुश्चरत्य स वायुः। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति, प्राप्ति सन्निहिति मरणे नहि नहि रक्षति डुक्रिन् करणे। अग्निवाणी पृष्टि भानु रात्रौ चिबुक समर्पित जानु, करतल भिक्षा करतल वासस्तदपि नमुश्चत्य सापाशः। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति, यावत् वित्तोपार्जन शक्तस्तावन्निज परिवारो रक्तः। पाश्चादावति जर्जर देहि वार्तां पृच्छति कोऽपि न गेहि। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति, जटिलो मुण्डिः लुञ्चित केशः काषायाम्बर बहुकृतवेशः। पश्यन्नपि च न पश्यति लोको ह्युदरनिमित्तं बहुकृतशोकः। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति, भगवत गीता किञ्चिदधीता गङ्गाजललवककणिका पीता। भगवत गीता किञ्चिदधीता गङ्गाजललवककणिका पीता। सकृदपि यस्य मुरारि शर्वा सकृदपि यस्य मुरारि समर्चा, तस्य यमः किं कुरुति चर्वां। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति, अङ्गं गलितं पलितं मुन्नं दशनविहीनं जातं तुण्डं। वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्य सापिण्डं। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति, बालास्तावत् क्रीडाशक्तस्तरुणस्तावत्तरुणीरक्तः। बालास्तावत् क्रीडाशक्तस्तरुणस्तावत्तरुणीरक्तः, वृद्धस्तावच्चिन्तामग्नः वृद्धस्तावच्चिन्तामग्नः, पारिब्रह्मणि कोऽपि न लग्नः। वृद्धस्तावच्चिन्तामग्नः पारिब्रह्मणि कोऽपि न लग्नः। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति, पुनरपि जननं पुनरपि मरणं पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरी शयनं। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरी शयनं। क्या दिव्य यह संसारे खलु दुस्तारे, कृपया पारि पाहि मुरारे। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरी शयनं। इह संसारे खलु दुस्तारे, कृपया पारि पाहि मुरारे। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति, पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः। पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः। पुनरप्ययनं पुनरपि वर्षं तदपि च तदपि न मुञ्चत्य समर्षम्। पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः। पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्य समर्षम्। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति,
वयसि गतैकः कामविकारः शुष्के नीरैकः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वैकः संसारः वयसि गतैकः कामविकारः शुष्के नीरैकः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वैकः संसारः नारीश्कः संसारः भज गोविन्दं भज गोविन्दं मूढमति नारीस्तनभरनाभिनिवेशं मिथ्या मायामोहावेशम् नारीस्तनभरनाभिनिवेशं मिथ्या मायामोहावेशम् एतन्मांसवशादिविकारं मनसिकविचारय वारं वारं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमती भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमती कस्त्वं कोऽहं कुत आयातः कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमती भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमती कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावयः सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति ज्ञेयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपमसज्रम् ज्ञेयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं नेयं सज्जनसङ्गे चित्तं देयं दीननदीनजनाय नन्दीनजनाय च वित्तम् ज्ञेयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं देयं देयदीननादिदेयं दीनजनाय च वित्तं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति यावज्जीवो निवसति देहे यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवती वायौ देहापाये भार्या विद्याति तस्मिन् काये यावज्जीवो निवसति देहे कुशलं धावत पृच्छति गेहे गतवती वायौ देहापाये भार्या विभ्याति तस्मिन् काये भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति सुखतः क्रियते रामा भोगः सुखतः क्रियते रामा भोगा भोगः पश्चादन्तः शरीरे शरीरे रोगः सुखतः क्रियते रामा भोगः रक्षन्दन्तः शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि च मुञ्चति पापाचरणं यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति भज गोविन्दं मूढमति रथ्या चरपट विरचित कन्धः रथ्या चरपट विरचित कन्थः पुण्य पुण्य विवर्जित पन्थः
नाहं न तु नाहं न त्वं नायं लोकस् नाहं न त्वं नाहं न त्वं नाहं न नाहं न त्वं नायं लोकस् तदपि किमर्थं क्रियति शोकः नाहं न त्वं नाहनायं लोकस्तदपि किमर्थं क्रियति शोकः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति कुरुति गङ्गासागरगमनं कुरुति गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् कुरुति गङ्गासागरगमनं व्रतपरिपालनमथवा दानम् ज्ञानविहीनः सर्वमतिनः मुक्तिं न भजति जन्म सतेनः ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्म सतेन ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्म सतेन भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमति इति श्री शंकराचार्य विरचितं चर्पटमञ्जरिका स्तोत्रं सम्पूर्णम्।